प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य रोम इत्यत्र G20 शिखरसम्मेलने भागग्रहणं करिष्यति। प्रधानमन्त्री स्वकीययात्रायाः प्रथमे दिवसे ह्यः यूरोपीयपरिषदः यूरोपीयायोगस्य च अध्यक्षाभ्यां सह अपि मिलितवान्। उत्कृष्टं सुदृढं च विश्वं निर्मातुम् आर्थिकसम्बन्धेषु पारस्परिकसम्पर्कसंवर्धनविषयेषु च भविष्यति चर्चा। प्रधानमन्त्रिणा नरेन्द्रमोदिना रोम इत्यत्र राष्ट्रपितुः महात्मगान्धिनः प्रतिमायां समर्पिताः कुसुमाञ्जलयः स्वागतसमये समागतैः भारतीयसमुदायजनैः कृतं हार्दं स्वागतं। जनैः मोदिनः जयकारयुतानि उद्घोषाणैः उद्घिष्टानि श्रीशिवताण्डवस्तोत्रं गीत्वा व्यक्तीकृताः स्वकीयाः अनन्यभावनाः। G20 सम्मेलनाय भारतस्य शेर्पा इति विशेषप्रतिनिधिना पीयूषगोयलेन उक्तं यत् G20 देशैः समर्थिताः कोविड निरीक्षणस्य सूच्यौषधप्रमाणपत्रस्य यात्रापत्रकाणां च पारस्परिकी मान्यतायाः भारतीयपरामर्शाः। राष्ट्रव्यापी सूच्यौषधप्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 5 कोट्युत्तर 1 अर्बुदमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। स्वस्थतामितिश्च समेध्य 1,9.98% मिता संवृत्ता। अपि च क्रीडावार्तासु PV सिन्धुः फ्रेञ्च ओपन प्रतिस्पर्धायाः उपनिर्णयात्मकं चक्रं प्राविशत्। अद्य PV सिन्धुः जापानस्य सायका ताकाहाशी च द्वन्द्वे सम्मुखी भविष्यतः। अभिवादे, अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य वेटिकन सिटी इत्यत्र पोप फ्रांसिस वर्येण सह मेलनमपि करिष्यति। अवधेयं यत् वेटिकन सिटी इति नगरी इटली देशस्य राजधान्यां रोम इत्यत्र स्थिता वर्तते। वेटिकन सिटी एकम् अन्यं सम्प्रभु राष्ट्रमस्ति यस्य सर्वोच्च पदाधिकारी पोप फ्रांसिस वर्यः वर्तते। प्रधानमन्त्रिणः नरेन्द्रमोदिनः इटली देशस्य राजधान्यां रोम इत्यत्र औपचारिकं स्वागतं जातम्। स्वागतसम्मानसमये प्रधानमन्त्रिणा गार्ड ऑफ ऑनर इत्यस्य निरीक्षणमपि कृतम्। अवसरे अस्मिन् इटली देशस्य प्रधानमन्त्री मारियो द्रागी समुपस्थितः आसीत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना इटली देशस्य प्रधानमन्त्रिणा मारियो द्रागी इत्यमुना सह द्विपक्षीया वार्ता कृता। वार्तायां नेतृद्वयेन 25-20-20सहस्रतमवर्षतः 25-20सहस्रतमवर्षपर्यन्तं द्विपक्षीयसहभागित्वयोजनायाः समीक्षा कृता। किञ्च व्यापारनिवेशादीनां सम्बन्धानां विस्तारीकरणस्य प्रतिबद्धता अपि साम्रेडिता। सममेव नेतृद्वयेन जलवायुपरिवर्तनेन सह योद्धुं सहयोगभावनायाः संकल्पो गृहीतः। प्रधानमन्त्रिणा नरेन्द्र मोदिना इटली देशे निवसितैः प्रमुखैः भारतीयैः हिन्दू सामुदायिक नेतृभिः गणमान्यैश्च सह मेलनमपि कृतं। किञ्च तैः विहितमानानां कार्याणामपि समीक्षा कृता। The Prime Minister is also meeting separately members of the Indian diaspora in Italy, friends of India from different organizations, including representatives of the Italian Hindu Union, the Italian Congregation for Krishna Consciousness, Sikh community and institutions. प्रधानमन्त्री नरेन्द्र मोदी G20 शिखर सम्मेलने किञ्च विश्वनेतॄणां 26तमे अन्ताराष्ट्रिये जलवायु शिखर सम्मेलने भागग्रहणं करिष्यति। स्वकीय यात्रायाः प्रथमे चरणे प्रधानमन्त्री मोदी इटली देशस्य प्रधानमन्त्रिणः मारियो द्रागी वर्यस्य निमन्त्रणे रोम इत्यत्र अद्यारभ्य श्वः पर्यन्तं G20 शिखर सम्मेलने सहभागं करिष्यति। शिखर सम्मेलने अस्मिन् G20 देशानां यूरोपीय संघस्य अन्यानाम् आमन्त्रितानां देशानां नेतारः
अन्ताराष्ट्रियसङ्घटनानां च प्रतिनिधयः सम्मिलिताः भविष्यन्ति। शेर्पा इति भारतीयेन विशेषप्रतिनिधिना पीयूष गोयलेन उक्तं यत् G20 देशैः कोविड परीक्षणस्य सूच्यौषधप्रमाणपत्रस्य यात्रापत्रकानां च पारस्परिक मान्यता सम्बन्धे G20 देशैः परामर्शान् समर्थनं कृतवन्तः। प्रधानमन्त्रिणा नरेन्द्रमोदिना स्वकीयायाः रोम यात्रायाः प्रथमे दिवसे राष्ट्रपितुः महात्मगान्धिनः प्रतिमायां पुष्पाञ्जलयः समर्पिताः। प्रधानमन्त्री स्वकीयेषु विदेशयात्रावसरेषु राष्ट्रपितुः अवश्यं स्मरणं करोति। प्रधानमन्त्रिणा नरेन्द्रमोदिना रोम इत्यत्र 16तमस्य G20 शिखर सम्मेलनस्य इतरं यूरोपीय परिषदः अध्यक्षेण चार्ल्स मिशेल वर्येण यूरोपीय आयोगस्य अध्यक्षया उर्सुला वॉन डेर लेयन वर्यया सह एकं संयुक्तम् उपवेशनमपि कृतम्। उपवेशनस्य अवधौ नेतृत्रयेण राजनीतिक सुरक्षा सम्बन्धैः व्यापार निवेशार्थिक सहयोगैः सह विगतस्य भारत यूरोपीय संघ शिखर सम्मेलनस्य 25-200तमीयया पथ निर्देशिकया सहितं भारत यूरोपीय संघयोः मध्ये सहयोगस्य समीक्षा कृता। उपवेशने एतस्मिन् जलवायु परिवर्तनं, कोविड महामारीं समेत्य वैश्विक क्षेत्रीय विकासं विषयेषु अपि चर्चा सञ्जाता। यूरोपीय संघस्य नेतृभिः भारतं सूच्यौषधीकरणे उत्कृष्ट प्रगतये अपि वर्धापितं भृशम्। उपवेशनानन्तरं प्रधानमन्त्रिणा ट्वीट सन्देश माध्यमेन उक्तं यत् नेतृभिः विश्वं प्रकृष्टं निर्मातुम् उद्देश्येन आर्थिक सम्बन्धान् उन्नेतुं जनानां जनैः सह सम्बन्धान् च संवर्धन उपायेषु चर्चा विहिता। प्रधानमन्त्रिणः इटली यात्रां The meeting with the President of the European Commission Council, as well as the meeting that has just been held with the Prime Minister of Italy, His Excellency Mr. Mario Draghi. The main issues of discussion were those really, if you look at it, those that relate to the G20 summit. There was a discussion on the issue of health recovery, recovery from COVID, economic recovery at a global level. There was a discussion on climate change issues, and also, of course, the discussion extended to some areas of regional and global interest, including the situation in Afghanistan. The Indo-Pacific were discussed in both meetings. The Minister highlighted India's perspectives on climate change, Afghanistan, the Indo-Pacific. The EU leaders, as well as the Italian Prime Minister, did congratulate Prime Minister for India's excellent progress on vaccination. Both in terms of the numbers of vaccines actually administered in our country, and also in terms of the percentage of people covered in terms of the first dose. प्रधानमन्त्रिणः इटली यात्राम् अभिलक्ष्य तत्रत्य जनेषु सविशेषः उत्साहः दरीदृष्टः। रोम इत्यत्र अवस्थितेन वार्ताहरेण अरुण शर्मणा कतिपयैः स्थानीयजनैः सह वार्ता कृता, ये जनाः सम्यक्तया हिंदी भाषया सह संस्कृत भाषामपि जानन्ति सुतराम्। प्रधानमन्त्री इटलीस्थायाः संस्थायाः इस्कॉन अनुयायिभिः सह मेलनं कृतवान्। अनेन तेषां तत्रत्य जनानां जीवनस्य सर्वविधपक्षेषु श्रीमद्भगवद्गीतायाः सन्देशप्रसारणाय सविशेषं योगदानं प्रशंसितं। विदेशसचिवेन हर्षवर्धन श्रृंगलावर्येण उक्तं यत् प्रधानमन्त्री नरेन्द्र मोदी तत्रत्य विश्वविद्यालयैः संस्कृतप्राध्यापकैः शोधच्छात्रैः सह अपि वार्तां विहितवान्। प्रधानमन्त्रिणा तत्रत्य जनानां प्राच्यविद्या, आयुर्वेद, संस्कृतभाषा समुन्नयन सन्दर्भे सम्पूर्णस्य भारतीय वाङ्मयस्य आत्मसात्करण सम्बन्धे च योगदानमपि अतितरां प्रशंसितम्। The Prime Minister is also meeting separately members of the Indian diaspora in Italy, friends of India from different organizations, including representatives of the Italian Hindu Union, the Italian Congregation for Krishna Consciousness, Sikh community and institutions involved in the commemoration of Indian soldiers who fought in Italy during the world wars. He's also interacting with several Indologists and Sanskrit scholars during the meeting. Prime Minister, of course, has been appreciative of the role played by community members in strengthening ties between India and Italy.
वित्तमंत्री निर्मला सीतारमणः रोम इत्यत्र G20 इत्याख्यस्य समूहस्य देशानां वित्तमन्त्रिभिः स्वास्थ्यमन्त्रिभिश्च सह उपवेशने भागं गृहीतवती। उपवेशनेऽस्मिन् महामार्याः निदानं सज्जाम् अनुक्रियां चाभिलक्ष्य दीर्घकालिकवैश्विकस्वास्थ्यवित्तनियमनस्य सुदृढीकरणे विशेषतः चर्चा अभूत्। वित्तमन्त्रिणा त्वरितकार्यान्वयने बलमपि दत्तं। प्रोक्तं च यत् सम्प्रति सुदृढस्य बहुपक्षीयसहयोगस्य प्रभावी शासनस्य महामार्याः निदानाय सतत वित्तपोषणस्य च आवश्यकता वर्तते। भारतीय जनता पार्टी दलस्य बृहत्तमं सदस्यताभियान कार्यक्रमं सम्बोधयन् योगी आदित्यनाथः प्रोक्तवान् यत् मेरा परिवार भाजपा परिवार इत्यभियानान्तर्गतं कार्यकर्तारः सम्बद्धाः सर्वे जनाश्च उत्तरप्रदेशे प्रत्येकमपि परिवारं भाजपा दलेन सह अवश्यमेव संयोजयेयुः। हम लोग अगले एक सप्ताह के अंदर दीपावली के भव्य आयोजन के साथ जुड़ेंगे। इससे पहले प्रत्येक उस परिवार को जो मेरा परिवार भाजपा परिवार इस लक्ष्य के साथ जुड़ना चाहता है, उन्हें जोड़ने के लिए आज हम सब यहां पर माननीय गृह मंत्री जी के नेतृत्व और मार्गदर्शन में एकत्र हुए हैं। हम विश्वास के साथ कह सकते हैं, जो लक्ष्य संगठन ने तय किया है उस लक्ष्य को प्राप्त करने के लिए आप सभी पदाधिकारी और कार्यकर्ता माननीय गृह मंत्री जी के मार्गदर्शन में प्राण प्रण से जुट करके एक समय सीमा के अंदर हर परिवार को भाजपा परिवार के साथ जोड़ने के लिए कार्य करेंगे। केंद्रीय गृहमंत्री अमित शाह गतदिने उत्तर प्रदेशे निर्वाचन प्रचाराभियानं समारब्धवान्। अमित शाह मेरा परिवार भाजपा परिवार इत्याख्यस्य सदस्यताभियानस्य शुभारम्भं कृतवान्। एतस्मिन् अवसरे श्री शाह प्रोक्तवान् यत् भाजपा दलीय शासनेन घोषणापत्रे समुद्घोषितेषु संकल्पेषु प्रायशः 90% मिताः संकल्पाः सम्पूरिताः वर्तन्ते। सममेव अमित शाहेन पूर्ण विश्वासः अभिव्यक्तः यत् आगामिषु निर्वाचनेषु मुख्यमन्त्रिणः योगी आदित्यनाथस्य नेतृत्वे भाजपा दलेन 300 अधिकेषु आसनेषु विजयः प्राप्स्यते। अमित शाहेन एतदपि प्रोक्तं यत् योगी आदित्यनाथस्य नेतृत्वयुतेन भाजपा दलीय शासनेन उत्तर प्रदेशः भ्रष्टाचार जातिवाद अराजकतत्त्वेभ्यश्च विमुक्तो सञ्जातः। एतस्मिन् अवसरे अमित शाहेन पूर्ववर्ती शासनानि अपि कट्वालोचितानि। उत्तर प्रदेश में कोरोना आया, बाढ़ आई, आप कहां थे? इसका हिसाब दे दीजिए। मित्रों, ये लोगों ने शासन स्वयं के लिए, परिवार के लिए और ज्यादा से ज्यादा सोच बहुत बड़ी हो गई तो अपनी जाति के लिए किया है, इसके अलावे किसी के लिए शासन नहीं किया। मोदी जी के नेतृत्व में योगी आदित्यनाथ ने जो सरकार चलाई, वो सरकार यूपी के हर गरीब गुरबे के लिए चली है, यूपी के युवा के लिए चली है, यूपी के महिला, दलित, पिछड़े और आदिवासियों के लिए। रक्षामंत्री राजनाथ सिंह डिलीवरिंग डेमोक्रेसी नरेंद्र मोदिनः द्विदशकयोः सर्वकार प्रमुख रूपेण समीक्षा इत्याख्ये राष्ट्रीय सम्मेलने भागं गृहीतवान्। सम्मेलनस्य समापन सत्रे श्री सिंह प्रोक्तवान् यत् प्रधानमंत्री श्री नरेंद्र मोदी विश्वसनीयतायाः आपत् प्रकरणं समाह्वान रूपेण स्वीकृतवान्, पूर्णरूपेण च अत्र विजयमपि सम्प्राप्तवान्। श्री राजनाथ सिंह प्रोक्तवान् यत् नरेंद्र मोदिनः 20 वर्षात्मक कार्यकालावधौ निरन्तर नित्यरूपेण च नूतनानि समाह्वानानि समधिगतानि, परं तेषु सर्वेषु श्री मोदी निरन्तरं विजयमपि सम्प्राप्तवान्। मैं मोदी जी के बारे में कह सकता हूं, बहुत सारी चुनौतियां उनकी जिंदगी में आई, लेकिन कभी भी चुनौतियों के सामने उन्होंने घुटना नहीं टेका है, बल्कि चुनौतियों पर उन्होंने विजय प्राप्त की है। और मैं उनके बारे में यह भी कह सकता हूं, उन्होंने जिस तरह से उन चुनौतियों का सामना किया, वो इफेक्टिव लीडरशिप और इफिशिएंट गवर्नेंस की एक केस स्टडी है। मैनेजमेंट के स्कूल में तो सचमुच इस एक केस स्टडी के रूप में पढ़ाया जाना चाहिए।
क्रीडावार्तासु 20-20 विश्वकप क्रिकेट प्रतिस्पर्धायां गतदिने वेस्ट इंडीज दलेन बांग्लादेश दलं 3 धावनाङ्कैः पराभूय प्रतिस्पर्धायां प्रथमः विजयः सम्प्राप्तः। तत्रैव बांग्लादेश दलं सततं 3 वारं पराजयं सम्प्राप्तवत्। एतस्यां स्पर्धायां वेस्ट इंडीज दलेन 7 क्रीडकहानिपुरस्सरं 42 धावनाङ्काः समर्जिताः। प्रत्युत्तरे बांग्लादेश दलेन 5 क्रीडकहानिपुरस्सरं 39 धावनाङ्काः एव समर्जिताः। बांग्लादेश दलपक्षतः लिट्टन दासः 44 धावनाङ्कैः सह सममेव दलनायकः महमूदुल्लाह 31 धावनाङ्कैः सह उत्कृष्टं प्रदर्शनं कृतवन्तौ। एकस्मिन् अन्ये द्वन्द्वे पाकिस्तान दलेन अफगानिस्तान दलं 5 क्रीडकैः पराजितम्। एतस्मिन् द्वन्द्वे अफगानिस्तान दलेन 6 क्रीडकहानिपुरस्सरं 44 धावनाङ्काः समर्जिताः। तत्रैव पाकिस्तान दलेन एतल्लक्ष्यं 5 क्रीडकपुरस्सरं सहजतया एव सम्प्राप्तम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।